श्रीगुरुभ्यो नमः। हरिः ओम्। श्री आदित्यहृदयस्तोत्रम् न्यासम् अस्य श्री आदित्यहृदयस्तोत्र महामन्त्रस्य अनुष्टुच्छन्दः। श्री आदित्यात्मा सूर्यनारायणो देवता सर्वत्र जयसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। जयतु जयतु सूर्यम् सप्तलोकैकदीपम् किरणशमितपापम् क्लेशदुःखस्य नाशम् अरुणकिरणगम्यम् आदिमादित्यमूर्तिम् सकलभुवनवन्द्यम् भास्करम् तन्नमामि। अथ श्री आदित्यहृदयस्तोत्रम्। ततो युद्धः परिश्रान्तम् समरे चिन्तया स्थितम् रावणम् चाक्रोधो दृष्ट्वा युद्धाय समुपस्थितम् दैवदैश्यसमागम्य द्रष्टुमभ्यागतोरणम् उभागम्य प्रदीत्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताचोगप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व वस्वन्दम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको एषः तेजस्मीदक्ष्मिभावनः एष देवासुरगणान् लोकान् पादिकपस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदक्कालः यमः सोमो हि पाम्बतिः पितरो वसवस्साद्याः यश्विनौ मरुदो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः गगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सकसाक्षिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः द्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोऽधिदेवः पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो भेदी रुक्यजुस्सामभारगः घनवृष्टिरपामित्रः विन्त्यवीति प्लवङ्गमः आदबीमण्डली मृत्युः बिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहधाराणाम् अधिपो विश्वभावनः तेजसामभि तेजस्वी द्वातचात्मन्नमोऽस्तु ते नमः पूर्वाय किरये पश्चिमायात्रये नमः ज्योतिर्गणानां पदये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युदेशाय सूर्यायादित्यवर्चसे वास्वदे सर्वभक्षाय रौद्राय वपुषे नमः तमोक्नाय हिमक्नाय चतुक्नाय मितात्मने कृतघ्नक्नाय देवाय ज्योतिषां पदये नमः तप्तचामीकरापाय बन्धये विश्वकर्मणे नमस्तमोऽपिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तथैव सृजति प्रभुः वायत्येष तपत् एषक पश्यत्येष कपस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् देवा च क्रतवश्चैव
क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कच्चित् नावसीतति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्प्रतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् शने महाबाहो रावणं त्वौ वदिष्यसि एवमुक्त्वा तदा कस्यः यजगाम च यदागतम् एतच्छ्रुत्वा मगातेजाः नष्टचोको भवत्तथा धारयामास सुप्रीदः राघवः प्रेतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् तिराशम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणन् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन मगता पते तस्य तृतोद्भवत् अदरवरविदन्निरीक्ष्य रामं मुदितमनः परमं प्रगृह्यमानः निशिचरपदि संक्षयौ विदित्वा सुरगण मध्यगतो वचस्वरेति तदो युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं चाक्रदो दृष्ट्वा युद्धाय समुपस्थितं दैव दैश समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य प्रवीत्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् हरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको एषः तेजस्वी लक्ष्मीभावनः एष देवासुरगणान् लोकान् पादिकपस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोदनदक्कालः यमः सोमो हिपाम्बदिः पितरो वसवस्साद्याः यश्विनौ मरुदो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः गगः पूषा कपस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्राक्षिः सप्त सप्तीर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोऽतिदेवः पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो भेदी रुक्यजुस्सामपारकः कणवृष्टिरपामित्रः विन्त्यवीति प्लवङ्गमः आदबी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नश्चक्रग्रगधाराणाम् अधिपो विश्वपावनः तेजसामपि तेजस्वी वातचात्मन्नमोऽस्तु ते नमः पूर्वाय किरये पश्चिमायात्रये नमः ज्योतिर्गणानां पदये दिनादिपदये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युदेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोक्नाय हिमग्नाय चतुर्ग्नायामिदात्मने कृतघ्नग्नाय देवाय ज्योतिषां पदये नमः तप्तचामीकराभाय वन्यहे विश्वकर्मणे नमस्तमोभिनग्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तथैव सृजति प्रभुः वायत्येष तपत्येषः पश्यत्येष कपस्तिभिः
एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्चक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापत्सु कृच्छ्रेषु गान्तारेषु भयेषु त कीर्तयन् पुरुषः कच्चित् नावसीतति राघव पूजयस्वैनमेकाग्रह देवदेवं जगत्पतिम् एतत् त्रिगुणदं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदा कस्यः जगाम च यदा गतम् एतच्छ्रुत्वा मगातेजाः नष्टचोको भवत्तथा धारयामास सुप्रीदः राघवः प्रेतात्मवान् आदित्यं प्रेक्षये जप्त्वा तु परं हर्षमवाप्तवान् तिराशम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्षये हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदे तस्य तुतोद्भवत् अतरवरविदन्निरीक्षय रामम् मुदितमनः परमं प्रगृह्यमानः निशिचरपदि संशयौ विदित्वा सुरगणमद्य गतो वचस्वरेति ततो युक्तः परिश्रान्तं समरे चिन्तया स्थितं रावणं चाक्रदो दृष्ट्वा युद्धाय समुपस्थितं दैवदैष समागम्य द्रष्टुमप्यागतोरणम् उपागम्य प्रवीत्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको एषः तेजस्वीलक्ष्मीभावनक एष देवासुरगणान् लोकान् पादिकपस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोदनदक्कालः यमः सोमो हि पाम्बदिः पितरो वसभस्साद्याः यश्विनौ मरुदो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः गगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्राक्षिः सप्तसप्तिर्मरीषिमान् तिमिरोन्मदनः शम्भुः द्रष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोऽतिदेव पुत्रः सङ्गः शिशिरनाशनः व्योमनादस्तमो भेदी रुक्यजुस्सामभारकः कनवृष्टिरपामित्रः विन्त्यवीति प्लवङ्गमः आदबीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भव नक्षत्रग्रहधाराणाम् अधिपो विश्वभावनः तेजसामभिचेदस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पदये दिनादिपदये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युदेशाय सूर्यायादित्यवर्चसे वास्वदे सर्वभक्षाय रौद्राय वपुषे नमः तमोक्नाय हिमक्नाय शत्रुघ्नायामितात्मने कृतघ्नक्नाय देवाय ज्योतिषाम्पदये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनग्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तथैव सृजति प्रभुः
वायत्येष तपत्येषक पश्चत्येष कपस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाच्चक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कच्चित् नावसीतति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्ववदिष्यसि एवमुक्त्वा तदा कस्यः जगाम च यदा गतम् एतत् श्रुत्वा मकातेजाः नष्टचोको भवत्तदा धारयामास सुप्रीदः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराशं यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्षये हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता पते तस्य धृतोद्भवत् अधरवरवदिं निरीक्षय रामं मुदितमनः परमं प्रगृह्यमानः निशिचरपदि संशयौ विदित्वा सुरगणमध्य गतो वचस्वरेति सूर्यं सुन्दरलोकनाथम् अमृतम् वेदान्तसारं शिवम् ज्ञानं ब्रह्ममयं सुरेशममलं लोकैक्यचित्तं स्वयम् इन्द्रादित्यनरादिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुं ब्रह्मा शिवस्वरूपहृदयं वन्दे सदा भास्करं पानो भास्करमार्ताण्ड चण्डरश्मे दिवाकर आयुर् आरोग्यम् ऐश्वर्यं विद्यां देहि नमोऽस्तु ते इति श्रीमद् वाल्मीकि रामायणे युद्धकाण्डे सप्तोत्तर शततं सर्गात्मकम् आदित्यहृदयस्तोत्रं सम्पूर्णम्। हरिः ॐ ॐ श्री गुरुभ्यो नमः। हरिः ॐ श्री आदित्य हृदय स्तोत्रम्। Ragini, stop. I have to stop.